व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते एतस्मिन् महाभाष्यव्याख्याने। वर्तमानसमये वयं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य विचारं कुर्मः। तत्र अद्य प्रथमं सूत्रं वर्तते खल यव माष तिल वृष ब्रह्मणश्च। एतस्य सूत्रस्य किं तात्पर्यम् इति विषये वदति काशिकाकारः यत् खल यव माष तिल वृष ब्रह्मण एतेभ्यः शब्देभ्यः यत् प्रत्ययः भवति तस्मै हितम् इत्येतस्मिन् विषये, अर्थात् पंचमन्तेभ्यः खल यव माष तिल वृष ब्रह्मणेभ्यश्च ब्रह्मेभ्यश्च अत्र हितम् इत्यर्थे यत् प्रत्ययः भवति। अयं यत् प्रत्ययः छ प्रत्ययस्य अपवादः भवति इति ध्येयम्। तेन अत्र छस्य अपवादः इति काशिकाकारेण लिखितम्। खलाहितं खल्यं, यवाहितं यव्यं, माषाहितं माष्यं, तिलाय हितं तिल्यं, वृषाय हितं वृष्यं, ब्रह्मणे हितं ब्रह्मण्यम एवं रूपेण यत् प्रत्यय कृते सति एते शब्दाः सिद्धाः भवन्ति। वृष्णे हितं ब्राह्मणेभ्यो हितम् इति वाक्यमेव भवति। अत्र यत् प्रत्ययः न भवति, वृष्यम् इति न जायते। वृष्णे हितं वृषण्यम् इति न भवति। एवमेव ब्राह्मणेभ्यो हितं तत्र ब्राह्मण्यम् इति न भवति। किमेतस्य विषये हेतुः? यतोहि तत्र यत् प्रत्ययान्तस्य तथा भूतस्य कुत्रापि प्रयोग एव न प्राप्यते इति कृत्वा अनविधानात् भवति। अतएव अत्र काशिकाकारः वदति वृष्णे हितं ब्राह्मणेभ्यो हितम् इति वाक्यमेव भवति। भवतु नाम यत् प्रत्ययः न भवतु, किन्तु छप्रत्ययस्तु भवितुमर्हति। तर्हि छप्रत्ययः भवतु, तदा उच्यते छप्रत्ययोऽपि न भवति अनविधानात्। तो छप्रत्ययोऽपि अनविधानात् न भवति। अपि इत्यनेन ज्ञायते यत् अनविधानात् यथा तत्र छ प्रत्ययः न भवति तथैव यत् प्रत्ययो न भवति। तेन वृष्णे हितं ब्राह्मणेभ्यो हितम् इति वाक्यस्यैव स्वरूपं तिष्ठति, न तु यत् प्रत्ययः न च तत्र छ प्रत्ययः। एवं रूपेण अत्र ज्ञातव्यं वर्तते। प्रश्नः भवति खल यव माष तिल वृष ब्रह्मणश्च इति सूत्रे अत्र चकारः किमर्थः दत्तः वर्तते, किं प्रयोजनं तस्य वर्तते? अत्र काशिकाकारः वदति चकारः अनुक्तसमुच्चयार्थः। चकारः इत्यस्य तात्पर्यम् इत्थं वर्तते यत् एवमूतः कश्चन शब्दः यस्मात् यत् प्रत्ययः प्रसिद्धः वर्तते, किन्तु
यत् प्रत्यय विधायकं किमपि सूत्रं तथा न प्राप्यते तत्र चकारात् सः शब्दः प्रकृतित्वेन अत्र गृह्यते। यथा रथाय हितं रथ्या, अत्र मार्गस्य कृते रथ्या इति प्रयोगः भवति। अतः अत्र रथशब्दात् चकारात् रथशब्दं तत्र मत्वा यत् प्रत्यय कृते सति स्त्रीत्वविवक्षायां तत्र रथ्या इति रूपं जायते। रथाय हिता रथ्या एवं एतस्य विग्रहोऽपि भवति। भाष्यकारः तस्मिन् विषये किं वदति वयं तावत् अत्र पश्यामः। भाष्यकारः कथयति अत्र खल यव माष तिल वृष ब्रह्मणश्च इति सूत्रे अत्र वृषण इति शब्दः अत्र न पठ्यते, अपितु अकारान्तः वृष शब्दः अत्र गृह्यते। वृष शब्दोऽयम् अकारान्तः गृह्यते इति भाष्यपङ्क्तिरस्ति। यतो हि खल यव माष तिल वृष ब्रह्मणश्च इति खलश्च यवश्च माषश्च तिलञ्च अत्र वृषश्च इत्यभूतमर्हति। वृषण तत्र वृषाच इत्यपि पुल्लिङ्गे, नपुंसकलिङ्गे वृषच वृषञ्च वृषच इत्यपि भवति। एवं ब्रह्मच इति इतरेतर द्वन्द्वे कृते सति खल यव माष तिल वृष ब्रह्मणश्च इति भवितुमर्हति। अर्थात् वृष इति पदेन नान्तोऽपि ग्रहीतुं शक्यते, अकारान्तोऽपि ग्रहीतुं शक्यते। अतः अत्र भ्रमः भवति। तं भ्रमं किं सन्देहः भवति, न तु भ्रमः, सन्देहः भवति यत् नान्तो वा अयं वृषशब्दः अकारान्तो। अतएव भाष्यकारः अत्र निश्चयेन एतस्य व्याख्यानं कृतवान् यत् वृषशब्दः अत्र अकारान्तः एव गृह्यते, न तु नकारान्तः। अग्रेपि तावत् विवेचयति वृषण शब्दोऽपि नकारान्तोऽस्ति तस्य उपसंख्यानं कर्तव्यं वृषशब्दश्चादेशः वक्तव्यः वृष्णे हितम् इति विगृह्य वृष्यम् इत्येव यथा स्यात्। अत्र वृषण शब्दः नकारान्तः अस्ति, तस्य उपसंख्यानमत्र करणीयम्। वृषशब्दश्च तस्य वृषण इत्यस्य स्थाने आदेशत्वेन अत्र स्वीक्रियते। तेन वृष्णे हितम् इति विग्रहं विधाय अत्र ते इति सूत्रेण अत्र नस्तथिते इति सूत्रेण, क्षम्यतां, नस्तथिते इति सूत्रेण तेर्लोपे कृते सति वृष यत् वृष्य इति रूपं जायेत। अतः रूपविशेषे न तत्र कश्चन भेदः। अकारान्तात् वृषशब्दात् यति प्रत्यये कृते यादृशं वृष्यम् इति रूपं सिद्ध्यति तथैव वृषण शब्दादपि यत् प्रत्यये कृते सति वृष्यम् इति रूपं जायेत। अतः अत्र न कश्चन दोषः। फलतः वृषण इति शब्दः कथं न गृह्यते। वृषण शब्दोऽपि नकारान्तस्तस्य उपसंख्यानं कर्तव्यं। वृषण इत्यस्य स्थाने वृष इति आदेशः करणीयो वा। एवं रूपेण तत्र व्याख्यानम् अत्र वदति भाष्यकारः। कथं तत्र वृषण शब्दः नकारान्तः गृहीतव्यः उच्यते तथा ब्रह्मण शब्दोऽपि नकारान्तो गृह्यते। ब्रह्मण शब्दस्तु विकारान्तः गृह्यते एव। यदि ब्रह्मण शब्दः सर्वत्र नकारान्तः एव श्रूयते, किन्तु वृष शब्दः वृषण इत्यपि श्रूयते, वृष इत्यपि श्रूयते। तत्र तु स्वरूपद्वयं वर्तते। तत्र ब्रह्मण शब्दः नकारान्तः श्रूयते, नकारान्तश्च गृह्यते सर्वत्र। ब्राह्मण शब्दः अकारान्तः अपि अस्ति। ब्राह्मण शब्दः अकारान्तोऽपि अस्ति इत्युक्ते क्वचित् नकारान्तोऽपि स्यात्। एवं नहि, ब्राह्मण शब्दः सर्वत्र अकारान्तः एव गृह्यते। तस्य उपसंख्यानं कर्तव्यम्।
अत्र ब्राह्मणश्च अकारान्तः अपि अस्ति तस्य उपसंख्यानं कर्तव्यं ब्रह्मण शब्दश्च आदेशः भवति इति वक्तव्यम् तेन ब्राह्मणेभ्यः हितम् इति गृह्य ब्रह्मण्यमित्येव यथा स्यात् एवं करणीयम् तात्पर्यमिदं वर्तते तत्र नान्त शब्दः तत्र वृषण इति गृहीतव्यः एवमेव ब्राह्मण इति शब्दः गृहीतव्यः वृषण इत्यस्य स्थाने वृष इति आदेशः ब्राह्मण इत्यस्य स्थाने ब्रह्मण इति आदेशः भवति तेन वृष्यं ब्रह्मण्यम् इत्यादि प्रयोगाः सिद्ध्यन्ति न कश्चित् दोषः इति एकः विचारः समागतः भाष्यकारः वदति भवतां विचारः आगतः तत्र तर्के दृष्ट्या शोभनोऽपि दृश्यते किन्तु एवं रूपेण तस्य व्याख्या करणीया वा तत्तर्हि वक्तव्यम् उच्यते भाष्यकारः न वक्तव्यम् अत्र तथा कथनस्य आवश्यकता नास्ति कथमिति चेत् उच्यते समानौ अर्थौ एतौ वृषशब्दो वृषण शब्दश्च ब्रह्मण शब्दः ब्राह्मण शब्दश्च अर्थात यह यम अर्थम वृष शब्दः वक्ति तमेव वृषण शब्दो यम अर्थम ब्राह्मण शब्दः वक्ति तमेव ब्रह्मण शब्दोपि अर्थे भेदः नास्ति यदा उभौ अपि समानार्थौ स्तः आतश्च समानार्थौ एवं ह्याः कुतो न चरति ब्रह्मन् कुतो न चरसि ब्राह्मण उभयोः प्रयोगः अर्थात ब्रह्मन् इति शब्दः तत्र परब्रह्मवाचकोऽपि वर्तते हिरण्यगर्भवाचकोऽपि वर्तते ब्राह्मणवाचकोऽपि वर्तते वेदवाचकोऽपि वर्तते वेदो वै ब्रह्म इत्युक्ते ब्रह्मन् इति पदेन वेदस्यापि ग्रहणं भवति ब्राह्मणस्यापि ग्रहणं भवति एवं परब्रह्मणः अपि ग्रहणं भवति हिरण्यगर्भणः तत्र हिरण्यगर्भस्यापि ग्रहणं भवति ब्रह्मणा लोककर्तृणा एवं रूपेण तत्र वर्तते तो एवं अत्र विषयः यः वर्तते सः ब्राह्मणवाची यः ब्रह्मण शब्दः तस्य विषये अत्र चिन्तनं वर्तते अतएव उच्यते ब्रह्मण शब्दः ब्राह्मण शब्दश्च समानार्थौ एतौ वृष शब्दः वृषण शब्दश्च समानार्थौ एतौ यतो हि समानार्थौ एवं तत्र कथं समानार्थौ एतौ भवतः प्रयोगे दृश्यते यथा प्रयोगः वर्तते कुतो न चरति ब्रह्मन् तस्मिन्नेव अर्थे कुतो न चरति ब्राह्मण इति तादृशात् प्रयोगः दृश्यते समाद्धेतोः अत्र ब्रह्मण तत्र वृषण इति शब्दं पठित्वा ब्राह्मण इति शब्दं पठित्वा तत्र वृषिति आदेशः ब्राह्मण इति आदेशः एवं क्रियमाणे सति अत्र ज्ञानकृत गौरवापत्तिः भवति तो ही अर्थे भेदः स्यात् तर्हि तथा करणीयः तथा करणीयः किन्तु अर्थो एव अर्थभेदोऽपि नास्ति अतएव अत्र भाष्यकारः कथयति तत्र द्वयोः शब्दयोः समानार्थयोः एकेन विग्रह अपरस्मात् उत्पत्ति भविष्यति अविकन्यायेन अविरविकन्यायेन पदम् अत्र द्वयोः शब्दोः समानार्थयोः एकेन विग्रह अपरस्मात् उत्पत्ति अर्थात् एकेन विग्रहः भवतु अपरस्मात् तत्र प्रत्योत्पत्तिर्भवतु कथम् अविरविकन्यायेन यदा अत्र अवेर्मांसम् इति विग्रहः तत्र अवेर्मांस इति विग्रहं विधाय अविकशब्दात् तत्र प्रत्योत्पत्तिः करणीयं स्यात् तेन आविकम् इति भवेत् द आविक इति शब्दः सिद्ध्यते अत्र अवेर्मांसम् इति विग्रहः
विग्रहस्तु अविशब्देन भवति। प्रत्ययः अत्र केन भवति? प्रत्ययः भवति यत्र अविकशब्देन, तेन आविकम् इति रूपं जायते। एवमेव अत्रापि वृषण शब्देन ब्राह्मण शब्देन विग्रहः, प्रत्ययः अत्र वृष शब्दात् ब्रह्मण शब्दात् भवति। एवम् अपि कर्तुं शक्यते। उच्यते एवम् इहापि वृषाहितं विगृह्य वृष्यमिति भविष्यति, वृष्णे हतम् इति विगृह्य वाक्यमेव। अत्र भाष्यकारः व्यवस्थां तत्र ददाति। कथयति वृषाहितं यदा एवं विग्रहः क्रियते तदैव वृषशब्दात् यत् प्रत्यय कृते सति वृष्यम् इति रूपं जायते। यदा वृष्णे हितम् इति तत्र विग्रहः क्रियते तर्हि वाक्यमेव भवति, तत्र वृष्यम् इति रूपं भवति। एवं ब्रह्मणे हितम् इति यदा विग्रहः क्रियते तर्हि ब्रह्मण्यम् इति रूपं जायते, अर्थात् ब्रह्मणशब्दात् यत् प्रत्यय कृते सति ब्रह्मण्यम् इति रूपं निषेध्यते। किन्तु ब्राह्मणेभ्यो हितं यदा एवं भूतः विग्रहः क्रियते तदा वाक्यमेव तिष्ठति इति एवं तात्पर्यम्। अतएव अत्र कथयति अत्र कैयटः यत् अत्र पूर्वं तु अत्र विगृह्य इति विषये चिंता वर्तते। विगृह्य इति प्रयोगः कथं भगवता भाष्यकारेण कृतः वर्तते। यतो हि एक कर्तृकत्वे क्त्वा प्रत्यय समान कर्तृकत्वात् अत्र क्त्वा प्रत्ययः भवति। अत्र भिन्न कर्तृकत्वं वर्तते, तो भिन्न कर्तृकत्वात् विगृह्य इत्यत्र क्त्वा प्रत्ययः कथं भवितुम् अर्हति? तो हि समान कर्तृकोः पूर्वकाले इति सूत्रेण क्त्वा प्रत्ययः भवति। समान कर्तृकयोः सतोः तत्र क्त्वा प्रत्ययः, अतः भिन्न कर्तृकत्वं वर्तते। भिन्न कर्तृकयोः कथम अत्र क्त्वा प्रत्यापत्तिः स्यात् इति दोषः केनापि कृतः स्यात्। एतद्विषये कैयटः प्रतिपादयति उत्पत्ति शब्देन उत्पादनम् उच्यते। उत्पत्ति शब्दः अत्र वर्तते। अत्र उत्पत्ति शब्दः सामान्य रूपेण उत्पत्तिवाचकः भवति, किंतु अत्र भाष्यकारः कैयटः कथयति उत्पत्ति शब्देन उत्पादनम् उच्यते न तो उत्पत्ति। कथमिति चेत् अंतर्भावितण्यर्थत्वात् पदे उत्पत्ति पदे अंतर्भावितण्यर्थः भवति। अस्माद् हेतु उत्पत्तिर्नाम उत्पादनम्। उत्पाद्यते यत् तत् उत्पादनम् एवं तस्य तात्पर्यं वर्तते। अंतर्भावितण्यर्थत्वात् तादृशं स्वरूपं वर्तते। तर्हि क्त्वा प्रत्ययः केन भवति? परावरयोगे च इति वा क्त्वा प्रत्ययः अथवा अत्र परावरयोगे च इति सूत्रेण क्त्वा प्रत्ययः। वृषण ब्राह्मण शब्दाभ्याम् अनविधानात् छ प्रत्ययः न भवति इति कैयटोऽपि तथैव प्रतिपादयति। एवं अत्र एतस्य सूत्रस्य विषये विचारः अतीव शोभनतया भगवता भाष्यकारेण अत्र विहितः। अग्रे तावत् सूत्रं वर्तते आत्मन विश्वजन भोगोत्तर पदार्थः। तात्पर्यं भवति एतस्य सूत्रस्य आत्मन विश्वजन इत्येताभ्यां भोगोत्तर पदाच्च प्रातिपदिकात् ख प्रत्ययः भवति
तस्मै हितम इत्येतस्मिन् विषये। अर्थात चतुर्थ्यंतात् आत्मन शब्दात् विश्वजन शब्दात् भोगोत्तर शब्दात् भोगोत्तर पदाच्च प्रातिपदिकात् ख प्रत्ययस्य विधानं भवति हितम इत्यर्थे इति तात्पर्यं जायते। एतदपि सूत्रं छ प्रत्ययस्य अपवाद सूत्रं वर्तते। अतएव अत्र काशिकाकारः कथयति छस्य अपवादः अयं ख प्रत्ययः। आत्मनि इति न लोपो न कृतः, यतो यत्र समासः भवति आत्मा च विश्वजनश्च भोगोत्तर पदम च येषां समाहारः आत्मन विश्वजन भोगोत्तर पदम तस्मात् आत्मन विश्वजन भोगोत्तर पदात्। अत्र आत्मन इति नकारस्य अंतर्वर्ती विभक्तिमादाय पदत्वं विधाय अत्र आत्मविश्वजन इति करणीयं। कथम आत्मनि इति प्रयोगः भगवता पाणिनिना कृतः। एतद् विषये उच्यते आत्मन इति न लोपः न कृतः। आत्मन इति न लोपः न कृतः। किमर्थं? प्रकृति परिमाण ज्ञापनार्थम्। अत्र प्रकृतित्वेन आत्मन इत्येव गृह्यते, न तु आत्म केवलम्। तो प्रकृति परिमाण ज्ञापनार्थम प्रकृति स्वरूप ज्ञापनार्थम अत्र नकारस्य लोपः न कृतः वर्तते। तो अत्र नकारस्य लोपाभावः कथं स्यात्? प्रकृति परिणाम ज्ञापनार्थं भवता उक्तं वर्तते सौत्रस्मात् इति वक्तव्यं। सौत्रत्वात् तत्र लोपाभावः इति वक्तुं शक्यते। तेन उत्तरपदग्रहणं भोग शब्देनैव सम्बध्यते। अनेन किम् आयातम्? अत्र एवं विग्रहः भवितुं कर्तुं शक्यते यत् आत्मा च विश्वजनश्च भोगश्च एवं तत्र तत्र आत्मजन विश्वजन भोगोत्तर। तो आत्मा च विश्वजनश्च भोगश्च अत्र एवं तत्र क्षम्यताम् तेन उत्तरपदग्रहणं भोग शब्देनैव सम्पद्यते। अर्थात अत्र एवं चेत् विग्रहः स्यात् आत्मा च विश्वजनश्च भोगश्च इति आत्म विश्वजन भोगाः एते उत्तरपदानि सन्ति यस्मिन् तत् आत्मन विश्वजन भोगोत्तर पदम तस्मात् आत्मन विश्वजन भोगोत्तर पदात् इति न वक्तव्यम्। कथम अत्र नकारस्य प्रकृति परिणाम ज्ञापनार्थम इति स्वीकारात्। तेन आत्मन इति पृथक् शब्दः, विश्वजन इति पृथक् शब्दः, भोगोत्तर इति पृथक् शब्दः, भोगोत्तर पृथक्। एवं रूपेण अत्र उत्तरपद ग्रहणं भोग शब्देन तत्र तेन उत्तरपद ग्रहणं भोग शब्देनैव सम्बध्यते, न तो विश्व आत्मन शब्दात् विश्वजन शब्दात् भोग शब्दात् इति तात्पर्यं वर्तते। इत्थम् आत्मने हितम् आत्मनीनम्। अत्र आत्माध्वानौखे इति प्रकृति भावः भवति। एवं विश्वजनेभ्यो हितं विश्वजनीनम्। अन्यथा अत्र किं स्यात्? अत्र टीलोपे कृते सति आत्मीनम् इति रूपं स्यात्, आत्मनीनम् इति न स्यात्। अतएव अत्र आत्मध्वानौखे कृते प्रयुक्ते आत्मन शब्दस्य तत्र अध्वन शब्दस्य
अत्र प्रकृतिभावो तेन टीलोपः न जायते। अतएव आत्मनीनम् इति जायते। एवं विश्वजनेभ्यो त्वं विश्वजनीनम् कर्मधारायात् एव इष्यते। अत्र विश्वजन इत्यत्र कर्मधारय शब्दः कर्मधारय समासत्र वर्तते। विश्वश्चासौ जनः इति विश्वजनः, न तु विश्वस्य जनः विश्वजनः। अथवा विश्वं तत्र एवं तत्र समासः नास्ति। विश्वस्य जनः इति षष्ठी समासः नास्ति, कर्मधारय समासः। विश्वः विश्वश्चासौ जनः इति विश्वजनः, विश्वः व्यापकः इति तत्र तात्पर्यं ग्रहीतुं शक्यते। तो विश्वजनेभ्यो हितम् इति विश्वजनेन अत्र बहुवचनानं वर्तते। कर्मधारयादेव इष्यते इति तत्र काशिकाकारः व्याख्याति। षष्ठी समासात् बहुव्रीहेश्च छ एव भवति। विश्वं जनः येषां ते विश्वजनाः इति बहुव्रीहि समासः। विश्वस्य जनः इति विश्वजनः इति षष्ठी समासः। अत्र एवं भूते विग्रहे अत्र छ प्रत्ययः भवति, न तु ख प्रत्ययः। तेन विश्वजनाय हितं विश्वजनीयम् इत्येव रूपं निष्पद्यते। अत्र काशिकाकारः वार्तिकं स्मरति। पञ्चजनादुपसङ्ख्यानं पञ्चजनशब्दादपि खो प्रत्ययस्य विधानं भवति। वार्तिकरीत्या अत्रापि पंचते जनाः इति पंचजनाः, अत्रापि कर्मधारय समासः। पंचते जनाः इति पंचजनाः, अत्र पंचते जनाः इति पंचजनाः। अत्रापि कर्मधारायात् इष्यते। पंचजनाय हितं नहीं, पंचजनेभ्यः हितम् इति पंचजनीनम्। अन्यत्र विषये अत्र पंचजनीयम्। अत्र पंचजनी इत्युक्ते तत्र पंचकारु पंचकारवः गृह्यन्ते इति धर्मशास्त्रे तथा उक्तं वर्तते। अत्र अथवा पंचजन इत्युक्ते चत्वारो वर्णाः रथकारश्च, यतोहि रथकारस्यापि तत्र याग कर्म विशेषे सर्वत्र नैव, तत्र रथकारस्यापि तत्र कर्म विशेषे यागाधिकारः वर्तते। अतएव अत्र वदति पदमञ्जरीकारः रथकार पंचमः चत्वारो वर्णाः पंचजनाः एवं रूपेण अत्र वदति। अत्र समासः कथं? दिक्संख्ये संज्ञायाम् इति सूत्रेण समासः। यदा अत्र पंचते जनाः इति पंचजनाः अत्र कर्मधारः नेष्यते, बहुव्रीहि क्रियते, षष्ठी समासो वा क्रियते, तदा अत्र छ प्रत्ययः भवति। अग्रे तत्र वार्तिकं वर्तते सर्वजनात् ठञ् खश्च इत्यपि वार्तिकं। तेन सर्वजनात् शब्दात् यदा ठञ् प्रत्ययः तदा सार्वजनिकं, यदा ख प्रत्ययः तदा सर्वजनीनम्। अत्रापि सर्वे ते जनाः इति सर्वजनाः इति एवं रूपेण कर्मधारय समासः। भिन्न विग्रहे तु अत्र छ प्रत्ययः सर्वजनीयम् इति भवति। एवं अग्रे तत्र एकं वार्तिकं वर्तते महाजनात् नित्यं ठञ् वक्तव्यः। महाजन शब्दादपि नित्यं ठञ् भवति। तत्र महान्तश्च ते जनाः इति महाजनाः, तेभ्यः हितम् इति महाजनिकम् इति ठञ् प्रत्ययः। अथवा महाश्चासौ जना इति महाजनः,
महाजनाय हितं महाजनिकम् इति भवति तत्पुरुषादेव। अत्रापि कर्मधारय समासः एव, तत् पुरुषाणां कर्मधारय एव। बहुव्रीहेस्तु छ एव भवति। महान्ताः जनाः यस्य इति महाजनः तस्मै हितं महाजनीनं महाजनीयम् इति भवति। छ प्रत्यय भोगोत्तर पदात् खल्वपि मातृभोगाय हितम् इति मातृभोगिनः, पितृभोगाय हितम् इति पितृभोगिनः। भोग शब्दः अत्र शरीरवाची वर्तते। केवलेभ्यः मातृदिभ्यश्च एव मात्रे हितं मातृयं, पित्रे हितं पितृयम् एव रूपेण छ प्रत्ययः भवति। राजाचार्याभ्यां च नित्यं राजन शब्दात् अर्थात राजपूर्व पदक भोगोत्तर पदम, आचार्य पूर्व पदक भोगोत्तर पदम यत् वर्तते। तो एवं तत्र राजाचार्याभ्यां भोगोत्तर पदाभ्यां अत्र ख प्रत्ययः भवति। अर्थात राजाचार्याभ्यां केवलाभ्यां न भवति कश्चन प्रत्ययः, भोगोत्तर पदाभ्यामेव प्रत्ययः इष्यते। तेन राजभोगिनः राजभोगाय हितं राजभोगिनः इति भवति। आचार्यादणत्वं च, किन्तु आचार्य शब्दः यत्र भवति तत्र णत्वं न जायते। तेन आचार्य भोगाय हितम् आचार्य भोगिनः केवलाभ्यां वाक्याम् एव भवति। केवलं राजन शब्दः, केवलम् आचार्य शब्दः, तत्तु राज्ञे हितं राज्यं या राजीनम्, आचार्याय हितम् आचार्यीणम् इति न भवति, वाक्यमेव जायते। एवं काशिका ग्रन्थे एतस्य तत्र महत् व्याख्यानं वर्तते। अस्तु तावत् भाष्यदृष्ट्या वयं विचारयामः। भाष्यकारः किं वदति यत् भाष्यकारः कथयति भोगोत्तर पदात् ख विधाने अनिर्देशः पूर्व पदार्थ हितत्वात्। भोगोत्तर पदात् प्रातिपदिकात् यदा ख प्रत्ययस्य विधानं भवति तदा अत्र अनिर्देशः, ख प्रत्यय विधाने तत्र निर्देशः नास्ति। अनिर्देशः इत्यस्य निर्देशः नास्ति इति वा अर्थः कश्चन अन्यो वा अर्थः इति प्रश्नः वदते। तदा उच्यते अगमकः निर्देशः अनिर्देशः। अत्र अगमकः निर्देशः इति तात्पर्यं तस्य आह ग्रन्थकारः। अगमकः निर्देशः अनिर्देशः, अर्थात गमकः बोधकः निर्देशः इति गमक निर्देशः, अगमकः अबोधकः निर्देशः अनिर्देशः। किं कारणम् उच्यते पूर्व पदार्थ हितत्वात्। अत्र हितत्वं पूर्व पदार्थस्य विषये भवति, उत्तर पदार्थस्य विषये न भवति। उत्तर पदार्थ किन्तु यत्र तत्पुरुष समासः तत्र किं भवति, पूर्व पदार्थस्य प्राधान्यं तु न भवति, उत्तर पदार्थस्य प्राधान्यं भवति। उत्तर पदार्थ प्रधानः तत्पुरुषः। अत्र प्रत्ययः भवति पूर्व पदार्थ प्रधाने च प्रत्ययः इष्यते। उत्तर पदार्थ प्रधानः तत्पुरुषः वर्तते। यथा पितृभोगाय हिते प्राप्नोति, तो पितृभोगाय हिते प्राप्नोति, एवं पित्रे चैव हित इष्यते। अतः अत्र कथं स्यात्? तत्र भाष्यकारः कथयति अयि भो अत्र भोगोत्तर पदमस्त्येव न, तर्हि किमस्ति? अत्र पितृशब्दात् भोगी नर प्रत्ययः भवति।
अत्र भोगी नर प्रत्ययः केन सूत्रेण भवति इत्यस्य निर्देशः न तु तत्र महर्षि पतञ्जलिना न च प्रदीपकारेण न चोद्योतकारेण कृतं वर्तते। तर्हि अत्र भोगिनर इति प्रत्ययः कथं भवितुमर्हति? एवं तर्हि भोगिनर प्रत्ययो विधास्यते इति अत्र वदति भाष्यकारः। एवमेव तत्र तस्य व्याख्यानमपि अत्र कैयटः नागेशश्च कुरुतः। अग्रे तावत् स्वयमेव वार्तिककारः तस्मिन् विषये व्याख्याति। भोगी नर इति चेद् वा वचनं भोगी नर इति यदि प्रत्ययः विधीयते तत्र वा वचनं कर्तव्यम्, अर्थात् विकल्पेन सः प्रत्ययः विहितो भवति। भोगी नर इति यदि प्रत्ययो विधीयते वावचनं कर्तव्यं मातृयः पितृयः इत्यपि यथा स्यात्। 6 प्रत्यय कृते सति मातृहितं मातृयः पितृहितं पितृयः इत्यपि स्यात्। अतः 6 प्रत्ययस्य विधानं भवेत्। अग्रे तावदुच्यते राजाचार्याभ्यां नित्यं। राजन शब्दात् आचार्य शब्दात् नित्यं तत्र नित्यं तत्र ख प्रत्ययः भवति। राजाचार्याभ्यां नित्यं। राजाचार्यः नित्यम् इत्युक्ते एतस्य तात्पर्यं किम् आयाति? अर्थात् राजपूर्वपदात् तत्र राजपूर्व पदार्थात् एवं भोगोत्तर पदार्थ आचार्यपूर्व पदार्थ भोगोत्तर पदार्थ शब्दात् तत्र कार्यं क्रियते। तेन राजभोगिनः आचार्यभोगिनः आचार्यभोगिनः इत्यत्र एकं विशिष्टं कार्यम् अत्र क्रियते। किञ्च तत् विशिष्टं कार्यं तदुच्यते आचार्यादणत्वञ्च। आचार्य तत्र आचार्य विषये अत्र उच्यते यत् आचार्यादणत्वञ्च। आचार्य पूर्वपदात् भोगोत्तर पदात् तत्र ख प्रत्ययस्तु भवति किन्तु णत्वं न भवति। तेन आचार्य भोगिनः इति रूपं तु जायते किन्तु अत्र णत्वं न भवति। आचार्यात् णत्वं आचार्य भोगिनः इति येन अग्रे तावत् उच्यते तस्मिन् विषये एव किं भोगी नर प्रत्ययः विधीयते इत्यतः राजाचार्याभ्यां नित्यमिति वक्तव्यम्। यदा अत्र राजन शब्दात् आचार्य शब्दात् भोगी नर इति प्रत्ययः विधीयते तर्हि राजाचार्याभ्यां नित्यं भोगी नर इति प्रत्ययः विधातव्यः। कथमिति चेत् कथं तत्र भवितुमर्हति? तदा उच्यते अत्र यत् नेत्या सर्वथा राजाचार्याभ्यां नित्यमिति वक्तव्यम्। अर्थात् राजाचार्याभ्यां नित्यमेव भवति इत्यर्थः। तर्हि ग्रामणि भोगिनः सेनानि भोगिनः अत्र उत्तरपदे इति ह्रस्वत्वं न प्राप्नोति। उत्तरपदं मत्वा अत्र ह्रस्वः क्रियते। तर्हि कथम् अत्र भवितुमर्हति इति प्रश्नः आयाति। तदा उच्यते भवतु न यादृशः पाठः सूत्रादिषु वक्त्रादिषु एव पाठः स्वीक्रियते तत्र भिन्नतया किमपि न गृह्यते। यथा न्यासमेव अस्तु तर्हि
पूर्वं यत् कथितं तन् स्मारयति। भोगोत्तर पदार्थ ख विधाने अनिर्देशा पूर्व पदार्थ हितत्वात्। तो एवं अत्र विधातव्यम्, तेन किमपि कार्यम् अवश्यमेव। अग्रे तावदुच्यते यत् नैष दोषः भोग शब्दः अयं द्रव्य पदार्थकः तत् यथा भोगवान् अयं देशः इत्युच्यते यस्मिन् गावः सस्यादि च वर्तन्ते। अत्र पूर्व पदार्थ हितत्वाद् यत् पूर्वं ननु चोक्तं भोगोत्तर पदार्थ विधाने अनिर्देशा पूर्व पदार्थ हितत्वात्, अतः अत्र कार्यं भवत्येव। तदा उच्यते नैष दोषः। अयं भोग शब्दः अस्तेव द्रव्य पदार्थः। अयं भोग शब्दः द्रव्य पदार्थः नाम द्रव्यवाचकः भवति। कथमिति तद् यथा भोगवान् अयं देशः भोगवान् वर्तते इत्युच्यते। अर्थात् यस्मिन् गावः सस्यानि च वर्तन्ते स भोगवान् देशः। यत्र गावोऽपि सन्ति एवं तत्र सस्यानि वनस्पतयश्च वर्तन्ते। एवं अत्र विचारः वर्तते। अग्रे तावत् तत्रैव उच्यते अस्ति क्रियापदार्थकः भोगवान् अयं ब्राह्मणः। अत्र क्रियावाचकोऽपि भोगशब्दः वर्तते। यः सम्यक् स्नानादिः क्रियाः अनुभवति। भोगवान् अयं ब्राह्मणः इत्युच्यते यः सम्यक् स्नानादिः क्रियाः अनुभवति। आदि इत्युक्ते तत्र भोजन शयनादि क्रीडनादि सर्वाः याः क्रियाः ताः सर्वाः गृह्यन्ते। एवमेव अग्रे उच्यते यत्र पितृस्थाभ्यः क्रियाभ्यः हितः संबंधात् अशो पित्रे हितो भवति तेन अत्र कार्यं स्यात्। अथवा भोग शब्दः शरीरवाच्यपि दृश्यते। शरीरवाच्य भोग शब्दः तद् यथा अहिरिव भोगैः पर्येति बाहुम् अहिरिव शरीरैरिति गम्यते। एवं भोग शब्दः अत्र शरीरवाच्य अपि वर्तते। अग्रे तावत् उच्यते एवं पितृशरीराय हितः पितृभोगिनः इत्यपि अत्र स्वरूपं जायते। अग्रे तावत् वार्तिकं वर्तते ख विधाने पंचजनादुपसंख्यानं। ख विना पंचजन शब्दादपि तत्र ख प्रत्ययः भवति। ख विधाने पंचजनात् उपसंख्यानं कर्तव्यं। ब्रह्म जनाय हितम् अत्र एव रूपेण विग्रहे सति अत्र उच्यते यत् ख प्रत्यय विधाने पंचजनात् संख्यान अर्थात् पंचजन शब्दात् संख्यान पंचजना हितं पंचजनीनः इति एव रूपेण एकरूपं भवति। कथमत्र भवितुमर्हेत् यत्र एवं अग्रेपि तथैव पंचजना इति विषये एकदम तत्र एवं उच्यते समानाधिकरण इति वक्तव्यम्। अत्रापि समानाधिकरणं पंचते जना इति पंचजना यो पंचानां जनाय हितः सः पंचजनीयः इति भवति पंचजनीनः न भवति। अर्थात् पंचानां जनाय हितः इत्युक्ते अत्र छ प्रत्ययः जायते ख प्रत्ययः न भवति। अग्रे तावत् सर्वजना ठञ् इति ठञ् च इति सूत्रं वर्तते। सर्वजन वाचका एवं अत्र अग्रे तावत् उच्यते
सर्वजनाहितः सार्वजनिकः सर्वजनीनः इति प्रयोगत्वं भवति। यथा ठञ् प्रत्ययः तर्हि सार्वजनिकः तथा सर्वजनीनः इति प्रयोगत्वं भवति। समानाधिकरण इति च वक्तव्यम्। एवम् अत्र सर्वजन शब्दात् तत्र कार्यं प्रवर्तते। अग्रे तावत् वर्तते वार्तिकं महाजनान् नित्यं। महाजन शब्दात् नित्यं ठञ् प्रत्ययः भवति। महाजनाय एवम् अग्रे उच्यते अत्रापि महाजनान् नित्यम् इति विषये यत् महाजनान् नित्यं ठञ् भवति तेन महाजनाय हितः महाजनिकः इति भवति। अत्रापि तत्पुरुष समास समस्तः एव शब्दः क्रियते बहुव्रीहो अत्र तस्य प्रवृत्तिः न भवति। अग्रे तावदुच्यते यत् तत्पुरुष इति वक्तं बहुव्रीहो मा भूत् महान् जातः अस्य इति महाजनः अत्र न भवति। येन महाजनः हितः महाजनीयः अत्र छ प्रत्ययः भवति। एवं अग्रे उच्यते एवं तर्हि अतिप्रसंगा सन्ति इति उपाधि। अति प्रसंगा भवतुम् इति उपाधि अत्र गृह्यते। उपाधि अत्र क्रियते। आद्यन्यासेपि उपाधि। आद्यन्यासेपि उपाधि भवति कर्तव्यं। यथा आत्मन् विश्वजने आत्मन् विश्वजन समानाधिकरण अत्र किं भवति यो विश्वेषां जनाहितः एवं भूते विग्रहे अत्र विश्वजन शब्दात् अत्र ये सन्ति तत्र तेषां विषये अत्र विश्वजन शब्दात् यथा विश्वजन शब्दात् अत्र छ प्रत्ययो भवति विश्वजनीयः जायते। एवं अग्रे तावत् अत्र उच्यते यत् अथ मतमेतत् अनभिधानात् आद्यन्यासे न भविष्यति। अनभिधानात् तत्र आद्यन्यासे। आद्यन्यासे अर्थात् आत्मविश्वजन इत्यादि विषये ते विश्वेषां जना हिता विश्वजनीय स भवति। अथ एतत् मतम् अत्र किमस्ति अत्र तावत् विश्वेषां जनानां हिताय हितः विश्व एवं अग्रे तत्र उच्यते विश्वजनीय विश्वेषां जनाय हितः विश्वजनीय इति भवति। अत्र विश्वजनीनः न भवति। कथमिति अथमतमेतत् अनविधानात् आद्यन्यासे न भविष्यति। अनविधानं भवति। तत्र तादृशः प्रयोगः कुत्रापि नास्ति। इहापि नार्थः उपाधिग्रहणेन अतः अत्रापि उपाधिग्रहणेन तत्र आवश्यकता नास्ति। इहापि अनभिधानात् न भविष्यति। एवं रूपेण अत्र एतस्य सूत्रस्य विषये विचारः अत्र कृतः। अग्रे तावत् सूत्रं वर्तते सर्वपुरुषाभ्यां णढयौ। अत्र सूत्र विषये काशिकाकारा वदति सर्वपुरुषाभ्यां अर्थात् सर्वशब्दात् पुरुष शब्दात् यथा संख्यं णढयौ प्रत्ययो अर्थात् सर्वशब्दात् ण प्रत्ययः पुरुष शब्दात् ढ प्रत्ययः भवति तस्मै हितम् इति यस्य विषये एतत् सूत्रं छ प्रत्ययस्य बाधा भवति। सर्वस्मै हितं सार्वम् एवं तत्र सर्वै अत्र सर्वस्मै हितं सार्वं पुरुषाहितं पौरुषेयम् इति एवं सर्वाण्णस्य वा वचनं
अर्थात सर्वत्र सर्वशब्दात् णो प्रत्ययः विकल्पेन भवति, तेन सार्वम् इति भवति, सार्वीयम् इति भवति। पुरुषात् बध विकार सम हत पुरुषात् बध विकार सम हत अत्र मन्ये कश्चन दोषः अत्र वर्तते, सम्यक्तया न पुरुषविकार एवम् अस्ति, तत्र अत्र मिस्प्रिण्ट् भवति, तत्र पूरयित्वा वदामि। एवमस्ति, पुरुषात् बध विकार समूह, विकार समूह तेन कृतेष्विति वक्तव्यम्। एवमस्ति, समः इति लिखितमासीत्, सः समूह इति शब्दः वर्तते। तो पुरुषात् बध विकार समूह तेन कृतेष्विति वक्तव्यम्, अर्थात पुरुषाय हितः इति पौरुषेयः बधः, पुरुषाय हितः विकारः इति पौरुषेयः विकारः, पुरुषाय हितः पुरुषाणां हितः समूह इति समूहः वर्तते। एवं अत्र वर्तते विचारः। एतस्य विषये भाष्यकारः विचारयति। सर्वपुरुषाभ्यां णढ इति सूत्रे सर्वाण्यस्य वा वचनम्, अर्थात् सर्वशब्दात् णो प्रत्ययः विकल्पेन भवति, सार्वः सर्वीयः। अत्र कश्चन प्रश्नः प्रदीपकारेण उत्थापितः। भाष्य तत्र वार्तिककारः सर्वात् णस्य वा वचनम् इति उक्तवान्। सर्वाण्यस्य निर्णासिक इति सूत्र अत्र अनुनासिक भवतेन सर्वाण्यस्य इति जायते। अत्र सर्वात् इति रूपं कथं भवितुमर्हति? सर्वशब्दः सर्वादिगणे पठितः, तेन सर्वस्माण्यस्य वा वचनम् इति वक्तव्यम्। सर्वाण्यस्य वा वचनम् इति कथं वक्तव्यम्? एतस्य विषये अत्र काशिका प्रदीपकारः प्रतिपादयति। अनुकरणात् सर्वनाम कार्याभावः, अर्थात अत्र सर्वाण्यस्य वा वचनम् इति सूत्रे सर्वशब्दः सर्वार्थवाचकः नास्ति, अपि तु सर्वशब्दवाचकः वर्तते। सर्वनाम संज्ञा कस्य? सर्वादिगण पठितानां सर्वार्थवाचकत्वे सति सर्वादिगण पठितानुपूर्वविमत्वं सर्वनामत्वम्। अत्र तादृशं स्वरूपं तस्य नास्ति। सर्वादिगण पठितानुपूर्वविमत्वात् तु वर्तते, किन्तु सर्वार्थवाचकता नास्ति। तो सर्वार्थवाचकत्वे सति सर्वनामादिगण पठितानुपूर्वविमत्वं सर्वनामत्वम् इति सर्वनामस्य लक्षणं, सर्वनाम्नः लक्षणं वर्तते। तद् न भवितुमर्हति। कथं? शब्द केवलं शब्दवाचकत्वम्। अतः अत्र सर्वशब्द अत्र अतएव तत्र वदति अत्र प्रदीपकारः अनुकरणत्वात् सर्वनाम कार्याभावः। सर्वनामानि इत्यन्वर्थ संज्ञा विधानात् अनाश्रितार्थस्य च शब्दरूपस्य अनुकरणम्। तो अनाश्रितार्थस्य अर्थात् सर्वनाम रूप अर्थस्य अनाश्रयणमत्र वर्तते। अतः शब्द स्वरूपस्य अनुकरणमस्ति। तो प्रकृतिभावादपि सर्वनामत्वं भवति यत्र। एवम् अत्र एतस्य विषये कथितम्। अग्रे तावत् पुरुषात् बधे इति वार्तिकम्। पुरुषात् बध इति वक्तव्यम्, अर्थात पौरुषेय पुरुषाय हितं पौरुषेयः बध। अत्र ढ प्रत्ययः भवति। यतो अत्र प्रकृतिद्वयं प्रत्ययत्वं, तेन यथा संख्यम् अनुदेशः समानां संबन्धे विदर् यथा संख्यं स्यात्। सर्वशब्दात् णौ प्रत्ययः, पुरुषशब्दात् ढ प्रत्ययः। एवं रूपेण अत्र स्वरूपमेतस्य जातम्। अत्रात् पुरुषात् बधे इति विषये भाष्यकारः कथयति केवलं बधे इति कथनं न्यूनं वर्तते। अन्येषामपि विषये तत्र
प्रयोगः प्राप्यते तद् यथा अत्र तर्हि न्यूनपूर्वकत्वं कथं स्यात् उच्यते पुरुषात् बध विकार समूह तेन कृतेषु इति वक्तव्यम् अर्थात् पुरुषाय हितः बधः पौरुषेयः पुरुषाय हितः विकारः पौरुषेयः पुरुषाय अत्र हितत्वेन अत्र यः समूहः वर्तते पुरुषेभ्यः हितः पौरुषेयः समूहः तेन कृतम् इत्यर्थे पुरुषेण कृतम् इति पौरुषम् इत्यस्मिन् अर्थेपि अत्र छ प्रत्ययः भवति ढक् प्रत्ययः भवति ढय प्रत्ययः क्षमता ढय प्रत्ययः तो तेन कृतम् इति यतो हि अत्र एवं भूतः प्रयोगः प्राप्यते यथा वेदः अपौरुषेयः पुरुषेण अकृताः सन्ति तो तेन कृतेति इत्येव अत्र उक्तं वर्तते अग्रे तावत् सूत्रं वर्तते तदर्थं विकृतेः प्रकृतौ तदर्थं विकृतेः प्रकृतौ इति सूत्रविषये अत्र काशिकाकारः कथयति पूर्वं तत्र प्रकृति विकृति शब्दस्य अर्थं वदति प्रकृतिः उपादानकारणं प्रकृतिः उपादानकारणं तस्यैव उत्तरम् अवस्थान्तरं विकृतिः तो विकृतवाचिनः प्रातिपदिकात् प्रकृतौ अभिधेयायां यथा विहितं प्रत्ययः भवति विकृतवाचिनः वाची यः प्रकृतवाचिनः प्रातिपदिकात् प्रकृतौ अभिधेयायाम् अर्थात् वाच्यं तत्र प्रकृतिः स्यात् तत्र यथा विहितं प्रत्ययो भवति यथा विहितं नाम येन सूत्रेण तस्य प्रत्ययस्य विधानं तत् प्रत्ययं भवति सः प्रत्ययः भवति तदर्थम् इति प्रत्ययार्थ विशेषणं तदर्थम् इति प्रत्ययार्थ विशेषणं भवति तत् इति सर्वनाम्ना तत्र विकृतिः परामर्श्यते अतः विकृत्यर्थायां प्रकृतौ प्रत्ययः यदा प्रकृति शब्दः विकृत्यर्थे स्यात् तदा तस्मात् विकृतिवाचकात् एवं तत्र प्रकृत्यर्थायां प्रकृतौ प्रत्ययः विकृत्यर्थायां प्रकृतौ प्रत्ययः भवति तदर्थग्रहणेन प्रकृतेः अनन्यार्थता ख्यायते अत्र अर्थग्रहणे तदर्थग्रहणेन प्रकृतेः अनन्यार्थता आख्याते अन्यार्थता अर्थात् यस्मात् विना न कमी भवितुमर्हति अत्र अग्रे तावद्विचार्यते यत् अत्र तदिति सर्वनाम्ना विकृतिः परां विकृत्यर्थायां प्रकृतौ प्रत्ययः विकृत्यर्थे यदा प्रकृतिः भवति तदा प्रत्ययः भवति तदर्थग्रहणेन अर्थात् विकृत्यर्थग्रहणेन प्रकृतेः अनन्यार्थता आख्याते अर्थात् अन्यस्मिन् अर्थे यदा प्रकृति भवति तदा तत्र न भवति कार्यं न प्रकृति विकार संभव मात्र प्रत्यय प्रकृति विकार संभव मात्र प्रत्यय न भवति किं तर्हि प्रकृतेः अनन्यार्थत्वे विवक्षिते प्रत्यय भवति तो प्रत्ययार्थस्य तदर्थत्वे सति सामर्थ्यात् लभ्या चतुर्थी समर्थ विभक्तिः केचित् तु तस्मै हितम् इत्यनुवर्तयन्ति अंगारेभ्यो हितानि एतानि काष्ठानि अंगारीयाणि काष्ठानि प्राकारीया इष्टकाः वंकव्यं दारु विचव्यः कर्पासाः तो अत्र एतेषु स्थलेषु तत्र यत् प्रत्ययः भवति इति कैश्चित् उक्तं वर्तते तदर्थमिति किं यवानां धानाः
धानानां सक्तवः अर्थ प्रत्यंतर निवृत्तिश्च विवक्षिता न तादार्थम अतः प्रत्यंतर तत्र विवक्षणीय तादार्थम अत्र विवक्षित तादार्थस्य विषय विवक्षा न करनी इत्यर्थः। धानानां सक्तवः न लाजानाम् एवं क्षम्यतां तदर्थमिति किं धाना यवानां धानाः अत्र अतः तदर्थ विषये तत्र प्रत्ययः भवति यतो हि सूत्रं यद् वर्तते तदर्थं विकृतेः प्रकृतौ इति रूपयते। तो यत्र तदर्थं नास्ति तदा न भवति। यवानां धानाः धानानां सक्तवः प्रकृत्यन्तर निवृत्तिरत्र विवक्षिता वर्तते तादर्थं विवक्षितं नास्ति। धानानां सक्तवः न लाजानाम् एवं रूपेण अत्र विवक्षितं भवति। अग्रे तत्र विकृतेरिति किम् उदकार्थः कूपः अत्र विकृतार्थे नास्ति। विकृतग्रहणे अक्रियमाणे वा काचित् प्रकृतिर्गृह्यते न उपादानकारणमेव भवति च कूपः उदकस्य भवति। एवं अत्र विकृति ग्रहणे क्रियमाणे अक्रियमाणे च या काचित् प्रकृति गृह्यते न उपादान कारणमेव भवति च कूपः उदकस्य प्रकृतिः तत्र उत्पादनात् तत्र एवं किमायाति यत भवति च कूपः उदकस्य प्रकृतिः तत्र उत्पादनात् न तु उदकं तस्य प्रकृतिः उदकं तस्य प्रकृतिः नास्ति अन्यत्रापि तत्र सत्त्वात् अत्यंत भेदात् प्रकृतौ इति किम् अस्यर्थः कोशः कोशी असि अयसः विकृतिर्भवति ऐसी ऐसा विकृतो भवति। एवं अग्रे तावत् उच्यते द्वयोरपि प्रकृति विकृत्योः ग्रहणे विवक्षितं प्रकृति विकृत भावः लभ्यते। द्वयोः प्रकृति विकृत्योः ग्रहण विषये अत्र विवक्षितं यत् विवक्षितः यः प्रकृति विकार भावः सैव लभ्यते तस्यैव ज्ञानं भवति। एवं रूपेण काश्यग्रन्थे प्रतिपादितं। भाष्यग्रन्थे च तदर्थमिति कृत्य नामभ्यष्ठै इति लिखितम्। अत्र कृत्य नाम इति शब्दः अत्र नूतनः शब्दः दृश्यते। किं तात्पर्यं तस्य? एतस्य विषये अत्र प्रदीपकारः कथयति अवश्य कर्तव्यत्वात् करणाहर्तात् वा कृत्याः उत्सवाः। अत्र कृत्य इति शब्देन उत्सव इति तो अवश्य कर्तव्याः करणार्हाः इति कृत्याः। अत्र क्री धातोः क्यप् प्रत्ययः तुगागमः तेन कृत्याः इति भवति। तन्नामभ्यः कृत्य नामभ्यः इत्यर्थः अर्थात् उत्सव नामभ्यः शब्देभ्यः तात्पर्यमिदं वर्तते। तो तदर्थमिति कृत्य नामभ्यः ठञ् प्रत्ययः भवति। यथा इन्द्रमहार्थं हितम् इति ऐन्द्रमहिकम् गंगा महार्थम कार्यम इति गंगा महार्थम। एवं अग्रे तावत् उच्यते एवं तत्र इंद्र एवं तत्र इंद्र महार्थम ऐन्द्रमहिकम् गंगा महार्थम इति गंगा महिकम् कशेरुः एवं तत्र कशेरुः
कशेरु यज्ञः तत्र कशेरु यज्ञार्हम् इति काशेरु यज्ञिकम् एवम् अत्र एते प्रयोगाः दर्शिताः। अग्रे तावत् प्रयोजनं वर्तते। कथमिति नवा प्रयोजन कृतत्वात् नवा कृत वक्तव्यं किं कारणं प्रयोजनेन कृतत्वात् यदि इन्द्रमहार्थम् इन्द्रमहाः तस्य प्रयोजनं भवति तत्र प्रयोजनम् इत्येव सिद्धं। प्रयोजनम् इति सूत्रेण प्रयोजनम् इति सूत्रस्य तात्पर्यं भवति वदामस्तावत् प्रयोजनम् इति सूत्रमेव वर्तते। अत्र एतस्य सूत्रस्य विषये अत्रोच्यते यत् प्रथमान्तार्थात् प्रथमासमर्थात् अस्य प्रयोजनम् इत्यर्थे अत्र ठञ् प्रत्ययः भवति। इति सूत्रस्य प्रयोजन इति सूत्रस्य अर्थः जायते। तेन इन्द्रमहाः प्रयोजनम् अतः अत्र इन्द्रमहाः प्रयोजनम् अस्य इति विग्रहः तस्य जायते। तेन ऐन्द्रमहिकम् एवमेव गंगा महः एवं अग्रे तावत् एतस्मिन् विषये उच्यते प्रयोजनम् इति अर्थमादाय यथा पूर्वोक्तम् आसीत् तद्वत् एव अत्र प्रयोजनशब्दः अत्र गृहीतः वर्तते। अतः भाष्यकारः अत्र प्रतिपादयति यत् प्रयोजन इत्येव अत्र सिद्धं वर्तते। अतः प्रयोजन विषये एतस्य स्वरूपं तथा नास्ति। नवा प्रयोजनेन कृतत्वात् अतः कथम् अत्र भवितुमर्हति एवं तत्र व्याख्यानं कृतम्। अत्र प्रयोजन शब्दः अत्र कारणवाचकः भवति। प्रयुज्यते अनेन इति प्रयोजनम् और प्रयुज्यते इति प्रयोजनम्। फलतः अनेन विग्रहेण अत्र फलमपि अर्थः भवति कारणमपि भवति। द्वयोः अपि ग्रहणं वर्तते। एवम् अत्र तात्पर्यम् एतस्य आयाति। नागेशः कथयति ऐकागारिकानुप्रवचनीयाद्यनुरोधेन उभयमपि तत्र गृह्यते। ऐकागारिक अनुप्रवचनीय इत्यादि शब्द साधुत्वानुरोधेन अत्र प्रयोजन शब्दः फलवाची अपि गृह्यते प्रयोजनवाची अपि गृह्यते। तो एवं रूपेण एतस्य सूत्रस्य व्याख्यानं सम्पद्यते। अत्रैव विरामः भवति अद्यतनस्य पाठस्य। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।